ओम नमो भगवते वासुदेवाय। अथ नवमोऽध्याय। सूत उवाच। इति भीतः प्रजाद्रोहात् सर्वधर्म विवित्सया ततो विनशनं प्रागाद् यत्र देवव्रतोपतत्। तदा ते भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा। भगवानपि विप्रर्षे रथेन स धनञ्जय सतैर्व्यरोचत नृप कुबेर इव गुह्यकैः। दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगा सहचक्रिणा। तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तम राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम्। पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजस्य शिष्यो रेणुकासुत वसिष्ठ इन्द्रप्रमदस्त्रितो गृत्समदोसित कक्षीवान् गौतमोऽत्रिश्च कौशिकोऽथ सुदर्शन। अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादय। तान् समेतान् महाभागानुपलभ्य वसूत्तमः पूजयामास धर्मज्ञो देशकालविभागवित्। कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहं। पाण्डुपुत्रानुपासीनान् प्रश्रयप्रयमसङ्गतान् अभ्याचष्टानुरागाश्रैरन्धीभूतेन चक्षुषा। अहो कष्टमहोन्याय्यं यद्यूयं धर्मनन्दनाः जीवितुं नार्हत क्लिष्टं विप्रधर्माच्युदाश्रयाः। संस्थिते अतिरथे पाण्डौ प्रथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवतीमुः। सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिव घनावलि। यत्र धर्मसुतो राजा गदापाणिर्वृकोदर कृष्णो स्त्री गांडिवं चापं सुहृत्कृष्णः ततो विपत्। न यस्य कर्हिचित् राजन् पुमान् वेद विधित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोभिः। तस्मादिदं दैवतन्त्रं व्यवस्य भरदर्षभा तस्यानुविहितो नाथा नाथ पाहि प्रजाः प्रभो। एष वै भगवान् साक्षादाद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरदिवृष्णिषु। अस्यानुभावं भगवान् वेदगुह्यतमं शिव देवर्षिर्नारदः साक्षाद् भगवान् कपिलो नृप। यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृदादथ सारथिम्। सर्वात्मनः समदृशो ह्यद्वयस्यानहङ्कृते तत्कृतं मतिवैषम्यं निरवद्यस्य न क्वचित्। तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मे सोंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः। भक्त्यावेश्यमनो यस्मिन् वाचा यन्नाम कीर्तयन् त्यजन् कलेबरं योगी मुच्यते कामकर्मभिः। स देवदेवो भगवान् प्रतीक्षतां कलेबरं यावदिदं हिनोम्यहम्। प्रसन्नहासारुणलोचनोल्लसन्मुखाम्बुजो ध्यानपथश्च दुर्भुज। सूत उवाच। युधिष्ठिरस्तदागर्ण्य शयानं शरपञ्जरे अपृच्छत् विविधान् धर्मान् ऋषीणाञ्चानुशृण्वताम्। पुरुषस्वभावविहितान् यथावर्णं यथाश्रमं वैराग्यरागोपाधिभ्याम् आम्नातोभयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः। धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्वविद्। धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थित यो योगिनच्छन्दमृत्योः वाञ्छितस्तूत्तरायणः। तदोपसंहृत्य गिरः सहस्रणीः विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते अमीलितद्रग्व्यधारयद्।
विशुद्धया धारणया हताशुभस्तदीक्षयैवाशु गदायुधव्यथ निवृत्त सर्वेन्द्रिय वृत्ति विभ्रमस्तुष्टावजन्यं विसृजन् जनार्दनम्। श्री भीष्म उवाच इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभुम्नि स्वसुखमुपगदे क्वचिद्विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाह। त्रिभुवनगमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मेऽनवद्या। युधितुरगरजो विधूम्रविश्वकचलुलितश्रमवाद्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमानत्वचि विलसत्कवचेस्तु कृष्ण आत्मा। सपति सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृतवति पार्थसखे रतिर्ममास्तु। व्यवहितप्रतनामुखं निरीक्ष्य स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यः चरणरतिः परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच्चलद्गुः हरिरिव हन्तुमिभं गदोत्तरीयः। शीतविशिखहतो विशीर्णदंश क्षदज परिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः। विजयरथकुटुम्ब आततोत्रे धृतहयरश्मिनितच्छ्रिये क्षणीये भगवतिरतिरस्तु मे मुमूर्षोः यमिह निरीक्ष्य हता गताः सरूपम्। ललितगतिविलासवल्गुहासप्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य गोपवध्वः। मुनिगणनृपवद्यसङ्कुलेऽन्धः सदसि युधिष्ठिरराजसूय एषाम् अर्हणमुपपेद ईक्षणीयो मम दृशिगोचर एष आविरात्मा। तमिममहमजं शरीरभाजां हृदि हृदिधिष्ठिदमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोह। सूत उवाच कृष्ण एवं भगवति मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तश्वास उपारमत् सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कळे सर्वे बभूवुस्ते तूष्णीं वयांसीव दिनात्यये। तत्र दुन्दुभयो नेदुर्देवमानववादिताः शशंसुः साधवो राज्ञां खात्पेदुः पुष्पवृष्टय तस्य निर्हरणादीनि सम्परे तस्य भार्गव। युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत्। तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभि ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुना। ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः। चकारराज्यं धर्मेण पितृपैतामहं विभुः श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।